तामर शिरस्तट रत्न दीप्ति तुया विभासि चरणाम्बुजयुग्ममीशम् अर्हन्ति मुन्नते पदे पदे मा विनमे तन्मूर्ति शोदभिषेक विधिं करिष्ये। अथ पौराणिक देववंदनायां पूर्वाचार्य कमंड सकल भाव पूजा वंदना स्तव समेतम श्री पंच महागुरु भक्ति पर काय कुर्व्यम। नौ बार नमोकार करें। प्रतिमा जिनस्य संस्नापयन्ति पुरहूत मुखादयष्टा सद्भाव लब्धि समयादि निमित्त योगा तथैव मुज्जल धिया कुसुमं क्षिपामि दिव्य पुष्पांजलि क्षिपामि। श्रीकार बनाए। श्रीपीठ क्लप्ते विशदाक्षतोदयी श्रीप्रस्तरे पूर्ण शशांक कल्पै श्रीवर्तके चन्द्रमसीति वार्तां सत्यापयन्ती श्रेयां लिखामि। ओम ह्रीं अर्हं श्रीकार लेखनं करोमि। पांडुशिला को स्पर्श करें। कनकाद्रीनिवं कम्रं पावनं पूर्णकारणं स्थापयामि परम पीठं जिनस्नाये भक्तिदा। ओम ह्रीं श्री परम पीठ स्थापनं करोमि। लोग बैठे। चामर सुदर्पण पीठ कुंभ तालध्वजा तप निवारक भूषिताग्रे वर्धसे नंदे जय पाठ पदावली सिंहासने जिन भवन्ते माहं श्रयामि। वृष्वादिषु वीरान्तान् जन्माप्तौ जिनचर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धरनाथ भगवान पांडुशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हे भगवान नमोस्तु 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 भगवान। अपने अपने स्थान पे खड़े हो जाओ। हाँ है। चारों दिशाओं में चार कलश रखे हैं, उन्हें स्थान नीलम स्ने परवर्य विधौ सुरेंद्र क्षीराब्धिवारि भिरपुरयदुद्धकों ताशं दृशानिव विभावे अथार्णीयान् संस्थापयि कुसुम चन्दन भूषिताग्रान् शातकुम्भे कुम्भोधान् क्षीराब्धिस्तु पूरितान् स्थापयामि जिनस्नाने चन्दनादि सुचर्चितान्। ॐ ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घ्य लें। आनंद निर्भर सुरे परमादिगानै वादित्रे पूरे जय कला प्रशस्तै उद्गीयमान जगति पति कीर्ति में पीठस्थलीं वसुविधार चर्योल्लसामि। ओम ह्रीं पीड़िताय जिनाई अर्घम निर्पामते स्वाहा। जय राजीव जी, सूचना दे रहा हूँ, आने वाली 12 जुलाई दिन शनिवार देवादिदेव मुनिश्वतनाथ भगवान का गर्भ कल्याणक है। ज्ञानोदय में स्थित भूगर्भ से प्रकटित विघ्नहर मुनिश्वतनाथ भगवान विराजमान है, जो दुनिया के सर्वाधिक एनर्जी वाले चिन्ह सहित पूरे भारत में एकमात्र मुनिश्वतनाथ भगवान हैं, जिनके आप दर्शन पूजन अभिषेक कर पाते हैं। तो आइए 12 जुलाई दिन शनिवार को ज्ञानोदय में आकर के मुनिश्वतनाथ भगवान का अभिषेक करें, महाशांति धारा करें और भगवान मुनिश्वतनाथ का प्रथम कल्याणक गर्भ कल्याणक को हम बड़े आनंद और उत्साह के साथ मनाएं, जिनकी एनर्जी सारी दुनिया में सर्वाधिक है। परम पूज्य निरापक श्रमण श्री सुधा सागर जी महाराज के सत्संग सानिध्य में 1 जनवरी 2018 को भूगर्भ से प्रकटित यहाँ विराजमान 51 जिन प्रतिमाओं सहित विराजमान मुनिश्वतनाथ भगवान, जिनके की एनर्जी और जिनके अभी जिन्होंने जिन्होंने आज तक अभिषेक किया है, उनके जीवन में सुख शांति समृद्धि आरोग्यता ऐश्वर्यताई सभी के लिए अवसर है। जो आ पा रहे हैं तो सौभाग्यशाली हैं, महासौभाग्यशाली हैं। नहीं आ पा रहे हैं तो वो भी अपना सौभाग्य बढ़ाएं ऑनलाइन के माध्यम से। 1,11,000 की राशि के माध्यम से, 11,000 की राशि के माध्यम से अपने परिवार के नाम की शांति धारा करा सकते हैं और अपने जीवन को मंगलकारी बना सकते हैं। प्रवन्दन गणैरपि हीन तप्त गत्वापि भक्ति वशदा परमादिदेव त्वं कल्मष गणोन् मथनाय देव शुद्धोदके रविनयामि महाभिषेकम्। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोते भगवते श्रीमते पवित्र तैलजनचति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि स जन्माप्तान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। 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 सकल भुवननाथम तब जनेन्द्रम सुरेन्द्रै रविष्माप्तम स्नातकम स्नाप्या यद्विश्वारामिता प्रदात भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। परम सुंदर शरीर विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। जल्दी खाली करो। ओम ह्रीं हरम सुगंधित बपू विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम श्वेतरहित विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम मलमूत्र रहित विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम हितमित वचन सहित विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम अतुल बल विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम श्वेत रक्त विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं अष्टाधिक सहस्र लक्षण विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम समचतुः संस्थान विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम वज्र विषम नारद सहनन विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम स्विच्छता विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम आकाश गमन विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम चतुर्मुख विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम दया दृष्टि विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम उपसर्ग रहित विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम कबलाहार रहित विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम संपूर्ण कला विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम नक्केश वृद्धि रहित विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम अपलक दृष्टि विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम छाया रहित विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम सर्वभाषा विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय नमः। जलन समामते स्वाहा। ओम ह्रीं हरम मैत्री भाव विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम दिशा निर्मलता विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम निर्मल आकाश विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम सर्व ऋतु फलित विशेषण युक्त श्री मुनीश्वरनाथ जिनेन्द्राय जलन नमः। समामते स्वाहा। ओम ह्रीं हरम निर्मल भूमि विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम स्वर्ण कमल विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम सुगंधित पवन विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम जय ध्वनि विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम गंधोदक वृष्टि विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम कंटक भूरहित विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम पंच आश्चर्य विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम धर्म चक्र विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम अष्टमंगल विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। बदलने आप देखो पीछे नीचे देख के उतरना, जगह कम है। हाँ आगे जाओ, आगे जाओ, आगे जाओ। हाँ पास में ही रहो, हाँ पास में। चलिए प्रारंभ करते हैं। ओम ह्रीं अरम अशोक वृक्ष विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम सिंहासन विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम भामंडल विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम छत्रत्रय विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम चतुष्षष्टि चामर विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम पुष्प वृष्टि विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दुंदुभि विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दिव्य ध्वनि विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत सुख विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत बल विशेषण युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अवधि ज्ञान बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति ओम स्वाहा। ह्रीं अरम मने पर ज्ञान बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम केवल ज्ञान बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम बीज बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम कोष्ठ बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। शुभंति स्वाहा। ओम ह्रीं अरम सभिन्न श्रोतत्व बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूर स्वादित्य बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूर स्पर्शत्व बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूर घ्राणत्व बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूरदर्शित्व बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम दूर श्रवणत्व बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। अंग महानिमित्त बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम प्रज्ञा समणित बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम प्रत्येक बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम बाधित्य बुद्धि ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अणिमा विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं महिमा विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं लघिमा विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं गरिमा विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं प्राप्ति विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम पराक्रम विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। बदलने बैठ जाओ, नीचे वहीं बैठ जाओ। ओम ह्रीं अरम ईशत्व विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम भाषित्व विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अप्रतिघात विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अंतर्ध्यान विक्रिया ऋद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम कामरूप विक्रिया ऋद्धियुक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम नवस्थलगामी चाणिद्युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम जलचारण क्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम जंघाचारण क्रियारिद्युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम फल पुष्पत्र चाणिद्युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम अग्निधूम चारण क्रियारिद्युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम मेघधारा चारण क्रियारिद्युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम तंतु चारण क्रियारिद्युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अरम ज्योतिष चारण क्रिया। क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम मरुच्चारण क्रियारिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम उग्र तप श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम दीप्त तप श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम तप्त तप श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम महातप श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम घोर तप श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम घोर पराक्रम तप श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अघोर ब्रह्मचर्य तप श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम मन वचन काय तिरोग बल श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम अमर्ष औषध सिद्धिक श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम छैल औषध सिद्धिक श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम जल औषध सिद्धिक श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम मल्ल औषध सिद्धिक श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम विप्रस औषध सिद्धिक श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम सर्व औषध सिद्धिक श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम मुख निर्विसृद्धि युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम दृष्टि निर्विसृद्धि युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम दृष्टि विसृद्धि युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम क्षीर श्रावीर सिद्धि युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम मधुस्रावीर सिद्धि युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम अमृतस्रावीर सिद्धि युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम सर्पी श्रावी सिद्धि युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम अक्षीण महान सिद्धि युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। जलनिशवन्ति स्वाहा। ओम ह्रीं अरम अक्षीण महालय रिद्धि युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमो रते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडय खंडय जय जय दय दय पच पच पाचय पाचय। ओम नमो अरम झम झीं छीं हम शा झम वोम ह्रा या शा छाम छीं छूम छे छै छोम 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 छम छा छीं ह्रां ह्रीं ह्रूं ह्रे ह्रौ ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावै द्रावै नमो रते भगवते श्रीमते। ठाट अस्माकं भारतवर्ष में जितने आचार्य मुनि are का क्षुल्लक जगह समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। अस्माकं कार्य सिद्धार्थम सर्वमार्थम श्रीमद् भगवत अरह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमती अर्चना जी जैन, श्रीमान राजीव जी, श्रीमती नीलम जी, मोक्ष जी, अक्षिता जी, तरुण जी, नंदिनी जी, अनुज जी, आरव जी, आबी जी, समस्त इंदौर ग्वालियर परिवार के शुभकामना। श्रेष्ठ नरेंद्र जी, नीलम जी, सुभाष जी, कमलेश जी, वरुण जी, ग्वालियर परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ श्रीमती कोकला देवी जी, हरीश जी, रेखा जी, अमन जी, प्राची जी, निशांत जी, लोहाड़िया परिवार देवली वालों के लिए मंगलमय शुभकामना। श्रेष्ठ आदर्श नर्सिंग महाविद्यालय नंदपुरी भागीदौरा के लिए स्थायी मान्यता हेतु मंगलमय शुभकामना। आदर्श नर्सिंग महाविद्यालय अनंतपुरी भागीदौरा बहुत बहुत मंगल परिवार शुभकामना। संजय जी, नीता जी, भाग्य जी, सयानी जी, भूमि जी, विजयन जी, सुषमा जी, ब्रह्मचारी विदुषी जी, हीरालाल जी, गुणमाला जी, कुलदीप जी, जागृति जी, आरुष जी, मोहनलाल जी, मंजुला जी, भागीदौरा परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ अनिल जी, प्रमिला जी, हर्षित जी, तन्वी जी, मायरा जी, अंशी जी, मनीष जी, मनीषा जी, उत्कर्ष जी, तान्या जी, आरती जी, निष्कर जी, अरहन जी, ऋतिक जी, काजल जी, कानपुर ग्वालियर परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रावक श्री राजन जी, रेखा जी, संकेत जी, रिद्धि जी, युगांग जी, शिवानी जी, सिद्धांत जी, रिद्धि जी, भव्य जी, देवांशी जी, बिजनौर उत्तरपुर परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी सुधा जैन पत्नी राकेश जैन विवाह वर्षगांठ की बहुत बहुत मंगल है। शैलेश जी, रोबिन जी विदिशा निवासना, पुष्पलता जी पत्नी प्रदीप जैन, नितेश जैन, अविष्का जैन केसरगंज अजमेर निवासना, आकांक्षा जी, मनीष जी, माही जी, अभियान जी समस्त परिवार आगरा निवासना, कमला देवी जी पत्नी राजेंद्र कुमार जैन समस्त परिवार टोंक रोड जयपुर निवासना, संगीता पत्नी रमाकांत जी जैन, विधि उमंग निष्ठा प्रियांक नियोनिका सत्विक समस्त परिवार सूरत के लिए शुभकामना, विमल कुमार जी, अक्षय जी, सुशीला जी, सोनल जी, अंतिमा जी बेत परिवार किशनगढ़ के लिए शुभकामना, श्रेष्ठी सुगंधा जी, कामटे श्रीमान बाबूलाल जी, विकास जी, विद्या जी समस्त परिवार मुंबई के लिए बहुत बहुत मंगलमय शुभकामना। श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य परसवर्गा प्रजंतुना। ओम वृष्वाद श्री वर्धमान पर्यंता चतुर्विंशति अरंतो भगवंता सर्वज्ञा परमंगल नाम दिया समस्त शांतिहारा परिवार मित्र च सिद्धिं तन्वन्तु सद्धर्म कार्य मित्र च सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् पासितंगराय श्रीमद रत्न तिरुपाय दिव्य तेज मूर्ते प्रभा मंडल मंडिताय द्वादश गण सहिताय चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्य शोभिताय अष्टादशोष षट्चत्वारि गुण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक में व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत ज्ञान दर्शन में सुखदाय तिलुग शंकराय सत्य ज्ञानाय ब्रह्मण भरत फणा मंडल मंडिताय ऋषि आरिकनाय घाति कर्म शंकराय अजरा अस्माकम श्रावक श्रीमती अर्चना जी, श्रीमान राजीव, श्रीमती नीलम जी, मोक्षा जी, अक्षिता जी, नंदिनी जी, अनुज जी, आरव जी, आभि जी, तरुण जी समस्त इंदौर परिवार, ग्वालियर परिवार शुभ नरेंद्र जी, नीलम जी, सुभाष जी, कमलेश जी, वरुण जी, अक्षय तरुण जी समस्त ग्वालियर परिवार शुभकामना, श्रेष्ठीमती कोकिला देवी जी, हरीश जी, रेखा जी, अमन जी, प्राची जी, निशांत जी, लोहाड़िया परिवार देवली की शुभकामना, श्रेष्ठ श्रीमान आदर्श नर्सिंग महाविद्यालय अनंतपुरी बागीदौरा के लिए स्थायी मान्यता हेतु मंगल संजय जी, नीता जी, भाग्य जी, सयानी जी, भूमि जी, विजयन जी, सुषमा जी, ब्रह्मचारी विदुषी जी, हीरालाल जी, गुड़माला जी, कुलदीप जी, जागृति जी, आरुष जी, मोहनलाल जी, मंजुला जी, बागीदौरा समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना प्रेषित करते हैं। श्रावक श्रेष्ठ श्रीमती अनिल जी, प्रमिला जी, हर्षित जी, तन्वी जी, मायरा जी, हंसी जी, मनीष जी, मनीषा जी, उत्कर जी, तान्या जी, आरती जी, निष्कर जी, अरहन जी, ऋतिक जी, काजल जी, कानपुर ग्वालियर परिवार के समस्त परिवार सुख शांति समृद्धि आरोग्यता की बहुत बहुत मंगलमय शुभकामनाएं। राजन जी, रेखा जी, संकेत जी, रिद्धि जी, गांग जी, शिवानी सिद्धांत जी, रिद्धि जी, भव्या जी, देवांशी जी, बिजनौर परिवार के लिए भी बहुत बहुत मंगलमय कजोड़ी लाल जी, श्रीमती प्रेमबाई जी, अखिलेश जी, जयंत जी, सरोज जी, महेश जी, बबीता जी, सम्यक जी, प्रणम जी, आर्ची जी, दर्शी जी, दिविशा जी और सौरभ परिवार हरिगढ़ वाले कोटा के लिए शुभकामना। श्रेष्ठ श्रीमती सुधा जी, राकेश जी, विवाह वर्षगांठ की मंगलमय शुभकामना। सली जी, रोबिन जी, विदिशा निवासना, पुष्पलता जी, पत्नी प्रदीप जैन, नितेश जैन, अविष्का जैन, केसरगंज में निवासना, आकांक्षा जी, मनीष जी, अभियान जी, माही जी, समस्त परिवार आगरा निवास, कमला देवी जी, पंडित राजेंद्र कुमार जैन, टोंक रोड जयपुर निवास, संगीता जी, पत्नी रमाकांत जी जैन, विधि जी, उमंग जी, निष्ठा जी, प्रियांक जी, निरंका जी, सात्विक जी, समस्त सूरत परिवार शुभकामना। विमल कुमार जी, अक्षय जी, सुशीला जी, सोनल जी, अंतिमा जी, वैद परिवार, कृष्ण सुगंधा जी, कामटे, श्रीमान बाबूलाल जी, विकास जी, विद्या जी, कामटे, समस्त मुंबई परिवार के लिए बहुत बहुत मंगल शुभकामना। व्याधिम घिनंतो व्याधिम घिनंतो व्याधिम घिनंतो श्री जिन अभिषेक अस्माकं सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा सिद्ध दुष्कर्मशाय दिव्य तेज मूर्तये नमः। श्री शांतिनाथाय शांति कराय, सर्व विघ्न प्रनाशनाय, सर्वगपत्य विनाशनाय, सर्पर्क छत्रभद्र विनाशनाय, सर्वरिष्ट शांति कराय। ओम ह्राम ह्रीं ह्रूं ह्रौरास्य अवसनम मम सर्वविघ्न शांतिं कुरु कुरु मस तुष्टिं कुरु कुरु मस पुष्टिं कुरु कुरु स्वाहा। मम कामं गति कामं वली कामं क्रोधं पापं वैरं च अग्नि वायु भयं सर्व शत्रु विघ्नं सर्वोपसर्गं सर्व विघ्नं राज भयं सर्व चोर दुष्ट भयं सर्व अस्तिक सिंहादि भयं सर्व ग्रह भयं सर्व दोष व्याधिं डामरं च सर्व परमंत्रं सर्व आत्मघातं परघातं च सर्व शूल रोगं कुक्षि रोगं अक्षि रोगं शिरो रोगं जर रोगं हृदय रोगं मधु रोगं can रोगं फंगस रोगं कैंसर रोगं लंपी रोगं समस्त रोगं च सर्व नरमारिं सर्व गजस्सुगो महिष्मारिं सर्व वासधान वचतो गुलपत्र पुष्प फलमारिं सर्व राष्ट्रमारिं सर्व क्रूर वैताल साकनी डाकनी भयानि सर्व वेदनीयं सर्व मोहनीयं सर्व वासमारिं अस्माकं श्रावक आदर्श नर्सिंग महाविद्यालय अनंतपुरी भागीदौरा की स्थायी मान्यता तो मंगलमय शुभकामना। श्रेष्ठ श्रीमती अर्चना जी, राजीव जी, श्रीमती नीलम जी, मोक्ष जी, श्रेष्ठ श्रीमान नंदिनी जी, अनुज जी, आरव जी, अभि जी, नरेंद्र जी, नीलम जी, सुभाष जी, कमलेश जी, वरुण जी, अक्षिता जी, तरुण जी, समस्त ग्वालियर परिवार के लिए बहुत बहुत इंदौर परिवार के लिए शुभकामना। श्रीमती कोकिला देवी जी, हरीश जी, रेखा जी, अमन जी, प्राची जी, निशांत जी, लोहाड़ी परिवार देवली के लिए शुभकामना। श्रेष्ठ श्रावक श्री अनिल जी, प्रमला जी, हर्षि जी, तन्वी जी, महाराज जी, अंशी जी, ग्वालियर परिवार शुभकामना। मनीष जी, मनीषा जी, उत्कर्ष जी, तान्या जी, आरती जी, निष्कर जी, अरहन जी, ऋतिक जी, काजल जी, कानपुर परिवार शुभकामना। राजन जी, रेखा जी, शंकर जी, रिद्धि जी, गांग जी, शिवानी जी, सिद्धांत जी, रिद्धि जी, भव्य जी, दिवांशी, बिजनौर परिवार के लिए बहुत बहुत मंगलमय शुभकामना प्रेषित करते हैं। अशुभ करजन दुखानि अशुभ करजन दुखानि अशुभ करजन दुखानि दुष्टन कतान मंत्र तंत्र दृष्टि मिष्टि छल छत्र दोषान सर्व दुष्ट देव दाना भी नन्हा सिंह योग्य दोषान सर अशुग्नि नागजनित विषयानि पर स्थावर जंगम वृश्चिक सर्पादिक दोषान सर सिंहचपत के दोषान पर शत्वाटन विद्वेषन मोहन वसीकरण दोषान ओम ह्रीं असभ्य श्री दिगंबर जन ज्ञानोदिति छित नारिल्य से प्रसिद्धार्थम जगत प्रसिद्धार्थम समत निर्वाण करण सन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर शांति पूरा पूरा सर जीवानंद सर जनानंद सर भव्यानंद सर गोकुलानंद सर राजानंद सर ग्राम नगर खेट करबट मट्टा पत्ता संभानंद सर्वानंदम कुरु कुरु स्वाहा। यस् सुखम त्रिशुलोकेशु व्याधि वृषम वर्जितम अभ्यम चमरुगं सस्त्रस्तु विदयते श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु। समस्त थानधारा परिवार के लिए मंगलमय शुभ, समस्त तीर्थ रक्षक समस्त गौरक्षक समस्त विधानकर्ता परिवार के लिए मंगल, जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके सामने, किसी परिवार को रोगी है दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य लाभ की मंगलमय शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शांति दें उन समस्त परिवार के लिए मंगलमय शुभकामना। तुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु गोत्र धनानि सदा सन्तु सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु सह। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु सह। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु सह। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु सह। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु सह। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु सह। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु सह। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु सह। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य वसना विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु सह। आयुर्बल्य सकल सुखफलेदल्पं धीरं वीरं सर्वचित कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रदे प्रतापं कांतिं शांति समाधि वृतता जिक्मां उत्तमां शांतिधारा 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 संपूजकानां प्रतिपालकनमतेन्द्र समान तपोधनानं देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शांति भगवत् जिनेन्द्र करोतु शांति भगवत् जिनेन्द्र करोतु शांति भगवत् जिनेन्द्र। शांतिनाथ मुनीश्वरनाथ भगवान की जय।